నా పేరు గీతాంక్ష. మా అమ్మ పేరు సుచరిత. మా నాన్న పేరు విష్ణువర్ధన్ రెడ్డి. మా మ్యామ్ పేరు లక్ష్మీ మ్యామ్. నేను 17 చాప్టర్ చెప్తున్నాను. ఓం శ్రీ ఓం శ్రీ కృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ సప్తదశోऽధ్యాయः. శ్రద్ధార్థవిభాగయోగः. అర్జున వాచ ఏ శాస్త్రవిధిముత్సృజ్య యజంత శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వమో రజస్తమః. శ్రీభగవానువాచ త్రివిధా భవతి శ్రద్ధా దేహినాం सा स्वभावजा सात्विकी राजसी चैव तामसी तांशनु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत. श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणां चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते तपो जनाः दम्भाहङ्कारफयुक्ताः कामरागबलान्विताः आहार कर्षन्त शरीरस्थं भूतग्राममचेतसः मां च मान्त शरीरस्थं तान् विद्यासु निश्चयान्. आहारस्तपि सर्वस्य त्रिविधः भवति प्रियः यज्ञस्तपस्तथा दानं तेषां वेतनमिमं शृणु. आयुसत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्याः आहारा सात्विकप्रियाः कट्वां ललवनात्युक्ष्णा तीक्ष्णरुक्षविदायिनः आहाररासस्यस्ताः दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपरीक्षितं चेत् उच्यते भरतश्रेष्ठ तयज्ञं विधिराजसम् शिष्टमपि चामेध्यम् उच्चस्तमपि च मेत्यं भोजनं तामसप्रियम् अपलाकाञ्चिभिर्यज्ञः विधिदृष्टो युज्यते यस्तव्यमेवेति मनः समादाय स सात्विकः अभिसन्धाय फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तयज्ञं विधिराजसं विधिहीनमसुष्ठानं मन्त्रहीनं दक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्ष्यते. देवद्विजगुरु प्राज्ञा भोजनं शौचमाचवं ब्रह्मचर्यमहिंसा च शारीरं तपमुच्यते. अनुद्वेगकरं वाक्यं सत्यं प्रियतं चेत् स्वाध्यायाभ्यजनं चैव वाङ्मयं तप उच्यते. मनःप्रसादसाम्यत्वं मौनमात्मविनिग्रहः भावसंस्कृतिरित्येतत् तपोमानसमुच्यते. श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपलाकाञ्चिभिर्युक्तैः सात्विकं परिचक्ष्यते. सत्कारमानपूजार्थं तम्बोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसंचलमध्रुवम्. दातव्यमिति यद्दानं दीयते मूढग्राहे मूढग्राह्यनात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं मूढग्राह्यनात्मनो यत् दातव्यमिति यद्दानं दीयते नोपकारिणि देशे काले च पात्रे च तत्तानं सात्विकं श्रुतम्. प्रत्यपकारार्थं परमुद्दिश्य वा पुनः दीयते च फले सृष्टं तत्तानं राजसंश्रुतम्. अदेशकाले यद्दानम् अपातभ्यस्तदीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम्. ॐ तत्सदिति निर्देशः ब्रह्मणस्य स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादो मित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलमिन्नतपक्रियाः दानः क्रियाश्च विविधाः
क्रियन्ते मोक्षे काञ्चिभिः सद्भावे साधुभावे च सदित्ये तत्पयुज्यते प्रशस्ते कर्मणि तथा सज्जतः पार्थ युज्यते यज्ञे तपसि दाने च सति चोच्यते कर्म चैव तततीयम् कर्म चैव तततीयम् सदित्येवाभिधीयते अष्टदया हुतं नक्तम् तपस्तप्तं कृतं चेत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो हि न च तत्प्रेत्य नो इह ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धार्थविभागयोगो नाम सप्तदशोऽध्यायः। Yes, ma'am. ఓకే గీతాక్ష, జై గురుదత్, చాలా బాగా చెప్పావు. ఇట్లాగే Thank you, మనం ma'am. ముందుకెళ్దాం. ఓకే Okay, okay, ma'am. ఓకే ఓకే, జై గురుదత్త.